पुंडलीक वरदा हरी विठ्ठल श्री ज्ञानदेव तुकाराम आदी शक्ती श्री गुरु भक्ती महाराज की जय सद्गुरु योग महाराज की जय नत्वा सूत्रकारंच प्रणतोस्मि मुनित्रयम् अस्तु ह्यः कति जातं कुत्रपर्यन्तम् आगतं ह्यः ऐवून रुर्लुक एवं ऐवज हैवरटला निमंगनम झभगडता जपगडता खपचडता चढतो कपेशसर हल इत्यादी सूत्राणी एतानि सूत्राणी कुतः आगतानि चेत् एते सूत्राणी महेश्वरात् आगतानि एतेषां सूत्राणां प्रयोजनं किं तर्हि वदन्ति अनादि संज्ञार्थानि एतानि सूत्राणि येषाम् अन्त्याः इताः येषाम् अन्त्याः के न कङचट न मयशश वयरल एते वर्णाः येषाम् अन्त्याः ते सर्वे इत्संज्ञकाः यस्य संज्ञा भवति स संज्ञकः या भवति सा संज्ञा भवति यथा मन्यतां पश्येयुः अयम् अक्षयः अस्ति तर्हि अक्षयः एतस्य संज्ञा वर्तते च अयं यः पिण्ड वर्तते पिण्डः अस्ति एतस्य पिण्डः इत्युक्ते एतस्य शरीरं तत् शरीरं संज्ञी वर्तते संज्ञी इत्यस्य कृते संज्ञकः अपि द्वितीयः शब्दः अस्ति अतः संज्ञी नाम संज्ञकः किं किं नाम एतस्य संज्ञा का अक्षयः च तस्याः संज्ञायाः संज्ञिकः पिण्डः एतस्य शरीरं पुनश्च उक्तवान् किरणः इयं संज्ञा एतस्य पिण्डः एतस्य शरीरम् इत्थं भवेत् माऊली तव का वर्तते इयं तुझी ही काय आहे संज्ञा संज्ञा तर माऊली इयं या संज्ञा वर्तते एतस्याः संज्ञायाः संज्ञिकः माऊली तु संज्ञा अस्ति माऊली तु संज्ञा वर्तते तस्य संज्ञिकः संज्ञकः कः वक्तव्यं वद मम पिण्डम् इति वद मम पिण्ड इत्युक्ते तव पिण्डं तव पिण्डः संज्ञी वर्तते अस्तु एषा तरस अनादि संज्ञार्थानि अण् इयं वर्तते सा संज्ञा अस्ति च अ इ उ एते संज्ञकाः एते किं सन्ति संज्ञी सन्ति संज्ञिनः सन्ति संज्ञकाः सन्ति अ इ उ एतेषां संज्ञा का अण् अ इ उ एतेषां संज्ञा का अण् अण् या संज्ञा वर्तते एतस्याः संज्ञायाः संज्ञकाः के अ इ उ एते संज्ञकाः सन्ति संज्ञिनः सन्ति वा ज्ञातं नो संज्ञार्थानि संज्ञार्थानि इत्युक्ते एतेषां सूत्राणां प्रयोजनं संज्ञा वर्तते तानि कति संज्ञानि कति संज्ञाः सन्ति त्रयश्चत्वारिंशत् एतं यदि गृहीतं चेत् त्रयश्चत्वारिंशत् संज्ञाः प्रत्याहारसूत्राणि भवन्ति अस्तु अग्रे किमस्ति हकारादिषु अकार उच्चारणार्थः ह य व र ल य म ङ न न झ भ घ ढ ध ज ब ग ड द ख फ छ ठ थ च ट त क प श ष स ह एतेषु सर्वेषु यः अकारः स कस्य कृते
उच्चारणार्थ। तर्हि एतेषु एक लकार अपि वर्तते, एकः कः वर्तते, लकारः अपि अस्ति। तद् लकारस्य किं प्रयोजनं, लकारे यः अकारः तस्य किं प्रयोजनं, लन् मध्ये तु इत् संज्ञकः, लन् मध्ये यः अकारः वर्तते तस्य इत् संज्ञा भवति, इत् संज्ञा भवति तस्य प्रयोजनमपि भवेत् किञ्चित्। तर्हि तस्य प्रयोजनं किं, लन् मध्ये यः अकारः वर्तते अनुनासिक अकारः, तेन र इति प्रत्याहारः भवति, इति प्रत्याहारसूत्रं भवति। तर्हि र इति यः प्रत्याहारः वर्तते तस्मिन् प्रत्याहारे कति वर्णाः आगच्छन्ति, द्वे वा द्वौ वर्णौ आगच्छतः। कः कः, ल र च, नहीं अस्तु, र ल च, ल र च न, र ल च, र च ल च इति द्वयोः र इति प्रत्याहारे ग्रहणं भविष्यति। अस्तु, हलन्त्यं किं सूत्रमस्ति, हलन्त्यम् इत्यस्य अग्रे एकः, एका संख्या वर्तते, अग्रे तिस्रः संख्या, तस्यापि अग्रे तिस्रः संख्या वर्तते, दृश्यते नु। तर्हि एतेषां सर्वेषां संख्यानां कोऽर्थः भवति, तर्हि एका एतस्य अर्थः भवति अष्टाध्याय्यः, एकः अध्यायः, एकः इत्युक्ते प्रथमः अध्यायः। तिस्रः या संख्या वर्तते तस्याः संख्यायाः कः अर्थः, पादः। किं भवति तस्याः अर्थः, पादः। अष्टाध्याय्याम् अष्ट अध्यायाः सन्ति, अष्टाध्यायी एव तस्य नाम वर्तते। कति अध्यायाः सन्ति तस्मिन्, जयश्री आगच्छन्तु, उद्यालोके रे, किती अध्याय आहेत अष्टाध्यायीमध्ये पोरं, 8 अध्याय। कति अध्यायाः सन्ति, अष्ट अध्यायाः सन्ति। एकस्मिन् एकस्मिन् अध्याये चत्वारः पादाः सन्ति। कति पादाः, चत्वारः। च एकस्मिन् एकस्मिन् पादे अधिकाधिकं चत्वारिंशताधिकं शतं सूत्राणि सन्ति, शतानि सूत्राणि। मॅक्झिमम 140 सूत्र आहेत एका पादात। पश्यतु, सर्वे पश्येयुः। अध्यायः, पादः, सुसम इत्युक्ते सूत्रसंख्या, सूत्रसंख्या। तस्मिन् अध्याये अधिकाधिकम् कः अध्यायः वर्तते, प्रथम अध्यायः, तस्य प्रथमः पादः। अत्र 75 इयं संख्या आगतवती। अतः किं ज्ञायते, एतस्मिन् पादे अधिकाधिकं 75 इति यावदेव सूत्राणि। ऋषि गच्छतु बहिः, स नरः तत्र कस्य कृते आगतवान्, स प्रष्टव्यन्तं किं प्रयोजनं वर्तते आगमनस्य। ज्ञातम्, पाणिनि अष्टाध्यायी नाम्ना एतत् ऐप् वर्तते, तत् सर्वे स्वस्य भ्रमणध्वनौ तद् किं डौन्लोड् गृह्णातु, सङ्ग्रहणं करोतु तस्य। अध्यायाः अधिकाधिकं कति सन्ति, अधिकाधिकम् अध्यायाः कति सन्ति, 8। पादाः अधिकाधिकं कति सन्ति, 4 आयाति, पुनश्च 1 आयाति। इत्युक्ते पादाः अधिकाधिकं कति सन्ति, 4, अध्यायः 8। तो अध्यायः, पादः, सूत्रसंख्या च। सर्वेषां सूत्राणाम् अग्रे संख्यात्रयं दृश्यते। तर्हि तेषु सर्वेषु संख्यात्रयेषु अपि प्रथमः यः संख्या वर्तते स अध्यायं दर्शयति, द्वितीया या संख्या वर्तते सा संख्या पादं दर्शयति, या अन्तिमा संख्या वर्तते सा संख्या
सूत्र संख्या दर्शयति नाम सूत्र क्रमांकं दर्शयति ज्ञातं हलन्त्यम् इति एतत् सूत्रमस्ति। तर्हि प्रथमा संख्या वर्तते एका, तस्य कः अर्थः प्रथमाध्यायः, प्रथमाध्यायस्य तृतीयः पादः, तृतीय पादे सूत्र संख्या वर्तते तिस्रः। अतः ज्ञातं प्रथमाध्यायस्य प्रथमपादस्य तृतीयः वा तृतीयम् इदं सूत्रम् अस्ति। इदम् इत्युक्ते हलन्त्यम् एतत् सूत्रम्, एतस्य संख्या वर्तते तृतीया। किं रे मग झालं का बोलणं? मग तो गेला की वर, तो गेला वर, मग ते त्याचे वडील आहेत काय? मग त्यांना बसा म्हणा या ना, असं काय केलं? हमदादाचा मित्र लय बहादर आहे. मी म्हटलं बखार तुझ्या मित्राचा फोन, पण तुम्ही भिवू नका, माझे मित्र चांगलेच असतात. म्हणजे बस खराब मित्र केला असं आपण म्हणत नाही का? आता एवढ्या शक्याला काय बोला? मी म्हटलं काय रे मित्र तू भिवू नका, तुम्ही माझा मित्र चांगलाच असते. तर अस्तु हां हलन्त्यं हां ज्ञातं किल सूत्रं, किं सूत्रमस्ति? हलन्त्यं. किं रे राम, किं वर्तते? काय अत्र आगच्छ, अत्र आगच्छ. किं किं त्याच्यात काय तू घेऊन आलता गाडी? मग आता देऊन द्या वापिस. मग तू तेवढे घ्यायला आलता कधी? कुठून? हलन्त्यं हाँ एतस्य सूत्रस्य अर्थः पश्यतु. उपदेशे अन्त्यं हल इति स्यात्. ऋषि डस्टर पाठिपेन. उपदेशे अन्त्यं हल हल इत् स्यात्. इयं वृत्ति वर्तते सूत्रस्य. इयं का वर्तते सूत्रस्य? वृत्ति. हलन्त्यं सूत्रे कति पदानि दृश्यन्ते, कति पदाः दृश्यन्ते? हल अन्त्यं, हल अन्त्यं, हल एकादश, अन्त्यमपि एकादश. प्रथम विभक्ति तस्य एक वचनम्, अतः एकादश एकादशम् उक्तवान्. हल अन्त्यम् एतस्य अर्थः किं भवति? हल अन्त्यं. तत्र धातु अपि न दृश्यते, क्रियापद अपि न दृश्यते. हल अन्त्यं शेवटचं हल. हल इत्युक्ते हकाराद आरभ्य लकार पर्यंत. प्रत्याहार सूत्राणि सर्वे पठितवन्तः नु. ये प्रत्याहार सूत्रः कति सन्ति? ते प्रत्याहार सूत्राणि इतः आनयतु, तत् इतः आनयतु, इयम् आसन्दिका इतः आनयतु. किम् उक्तवान् रे अहं? हाँ कति सन्ति प्रत्याहार सूत्राणि? कति सन्ति? 14 नु. प्रत्याहार सूत्राणि हा तत्तु तावत्. माहेश्वर सूत्राणि कति सन्ति? अस्तु 14 सूत्राणि. तो हल अन्त्यं, हल अन्त्यम् इत्यत्र क अर्थः भवति? केवलं हल एकादश, अन्त्यम् एकादश. अर्थपूर्णता तु अत्र न जायते. हल अन्त्यम्. अस्तु हल इत्युक्ते के वर्णाः व्यञ्जनाः एव हल. अन्त्यम् इत्युक्ते य अन्तिमे यस्य उपस्थिति वर्तते तम अन्त्यमिति वक्तव्यम्. अतः व्यञ्जनाः अन्ते उपस्थिताः अभूत्. किंचित अर्थबोधता जायते. क्रियापदपि नास्ति. केवलेन क्रियापदेन अपि कार्यं न भवितुं शक्नोति. अधिकाः पदाः अपि अपेक्षिताः वा अधिकानि पदानि अपि तत्र अपेक्षितानि. अतः तस्य कृते अधः एते वरदराजाचार्याः वृत्ति लिखितवान्, वृत्ति लिखितवान् वा लिखितवन्तः ते महोदयाः. उपदेशे अन्त्यं हल इत् स्यात्. यावती वृत्ति वर्तते. उपदेशे अन्त्यं
अत्र कति पदानि सन्ति उपदेशे एका सप्ततिः एकसप्ततिः 71 अन्त्यम एकादश हल एकादश स्यात् एकादश स्यात् स्यातां स्युः तस्य रूपं वर्तते हा कति पदानि सन्ति उपदेशे अन्त्यम हल इत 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 अपि एकादशे वा इत जगत् गच्छत् इत पञ्चपदानि सन्ति सूत्रे कति पदानि सन्ति द्वे पदानि सन्ति हल अन्त्यम वृत्तौ अपि हल अन्त्यम तो अस्ति एव अन्त्यम हल अस्ति नु अस्ति परंतु ये अन्यानि पदानि सन्ति उपदेशे इत स्यात् इति त्रीणि पदानि तानि पदानि कुतः आगतानि सूत्रे तु तानि पदानि न दृश्यन्ते पुनः कुतः आगतानि अतः तस्य कृते वदन्ति वृत्ति वर्तते अनुवर्तनं भविष्यति अनुवृत्ती भवेत अनुवृत्ती म्हणजे काय रे मागच्या सूत्रांमधून शब्द येतात काही अष्टाध्याय आहे का तुझ्या मोबाईल मध्ये रे ते तिकडे आहे का तो हां तर अष्टाध्यायीमध्ये कोणत्या सूत्र कोणत्या पदाची कुठं वृत्ती जाते हे स्पष्ट रूपाने लिहिलेलं असते अरे बापरे कसे वर्तते ते भ्रमणध्वनीतन अधिकम ॲपम वर्तते हरि जय जय राम उपदेशे अंत्यम हलित स्यात् उपदेशे इत्युक्ते उपदेशामध्ये उपदेशे इत्यस्य मराठी अर्थ क भविष्यति उपदेशामध्ये उपदेशामध्ये इत्युक्ते किं भवद्भिः किं श्रुतम् उपदेशस्य लक्षणं हितकथनं हितस्य कथनं यदा भवति तदा तम् उपदेशमिति वक्तव्यम् अत्र तथा अर्थ भवति किल न व्याकरणे उपदेश इत्यस्य अर्थ भवति प्रत्यया शिवसूत्राणि प्रत्यया शिवसूत्राणि आदेशा आगमास्तथा आगमास्तथा धातुपाठो गणपाठ पाठ उपदेशाः प्रकीर्तिताः प्रत्ययाश्वसूत्राणि आदेशागमास्तथा धातुपाठो गणपाठ उपदेशा प्रकीर्तिताः
अत्र लिखितं किल सर्वैः लिखितम् अधः संख्यात्रयं यत्र लिखितं तत्र टीकायां पश्यतु ग्रन्थे अधः संख्यात्रयं कुत्र लिखितवती कुत्र दृश्यते हा अस्तु तत्र उपदेश इत्यस्य अर्थः क भवति इति ते वदन्ति यतोहि उपरि गच्छतु सूत्रे हलन्त्यम् इत्यस्य वृत्ति पठतु कथं वर्तते वृत्ति उपदेशे अन्त्यं हल् इत् स्यात् उपदेश आद्योच्चारणं दृश्यते किल यत्र उपदेश लिखितं तस्य उपरि संख्यात्रयमस्ति नु अतः तत् संख्यात्रयं टीकायां पश्यतु टिप्पण्यां पश्यतु इति वदति नु तस्य भावः अयमेव अस्ति नु अधः पश्यतु तत्संख्यात्रयं पश्यतु किमस्ति तत्र लिखितं पश्येयुः पाणिनि कात्यायन पतञ्जलि च एते मुनित्रयम् एतत् मुनित्रयम् कर्तृकम् इत्युक्ते मुनित्रिभिः कृतं यत् पाणिनि कात्यायन पतञ्जलि कर्तृकम् इत्युक्ते त्रिभिः मुनिभिः कृतं यद् तत् कर्तृकम् त्रिभिः मुनिभिः कृतं यद् कर्तृकं प्रथम उच्चारणम् एतैः यद्यत् प्रथमम् उच्चारितं तान् सर्वान् उपदेशम् इति वक्तव्यम् तान् सर्वान् किं वक्तव्यम् उपदेशम् यद्यद् मुनित्रिभिः उक्तं तत्सर्वं न एतद् उक्तवन्तः प्रथम उच्चारणम् इदानीन्तनं मन्यतां तत्सर्वं किम् उपदेशम् तर्हि तेषाम् उपदेशानां संग्रहः किञ्चित् वर्तते न वा तर्हि वदति अस्ति केचित् तु उपदेशपदार्थम् इत्थम् आहुः केचित् इत्युक्ते काही लोक उपदेशपदार्थम् आहुः उपदेशपदार्थ कोणते आहेत ते सांगतात जय श्रीराम कुठं नाही ना आज नाही ना आज दशमी थोडी आहे उद्या आहे दशमी पण उद्या नाही आहे आपलं मुक्ताबाईला कीर्तन आहे उद्या नाही ते बंबाळ्याला पुढे आहे अजून मग जा ना मग तुम्ही असं जा ना उद्या नाही आपलं पुढे आहे अजून हां असं ठीक आहे या एक चक्कर मारून मग असं कुठं तिथंच काय बरं हां ठीक आहे या तुम्ही जय श्रीराम तरी यद जय श्रीराम आता झाला का रे येऊनच राहिला का ठीक आहे कर जेवण वगैरे अस्तु धातुसूत्र गणोनादि इथं टिप्पण्याम् अपि श्लोकं दत्तवन्तः ते पुनश्च एक नूतनं श्लोकम् अहम् उक्तवान् प्रत्ययाः अपि किम् उपदेशाः शिवसूत्राणि अपि उपदेशाः आदेशाः अपि उपदेशाः आगमाः अपि उपदेशाः तथैव धातुपाठः अपि उपदेशाः गणपाठः अपि उपदेशाः प्रकीर्तिताः कथिताः केन पठितम् एतानि सर्वाणि उपदेशानि वा एते सर्वे उपदेशाः सन्ति इति केन पठितं केन उक्तं पाणिनि कात्यायन पतञ्जलि कर्तृकम् इति त्रिभिः इत्युक्ते अत्र पश्यतु रे पाणिनिना उक्ताः प्रत्ययाः पुनश्च कात्यायनैः उक्ताः प्रत्ययाः पुनश्च पतञ्जलिभिः उक्ताः प्रत्ययाः सर्वैः शिवसूत्राणि तु एते न वक्तुं शक्नुवन्ति ये 14 सूत्राणि सन्ति ते शिवसूत्राणि अतः पाणिनिना उक्तानि शिवसूत्राणि इत्थं न भवितुं शक्नोति कात्यायनेन उक्तानि शिवसूत्राणि पुनश्च पतञ्जलिना उक्तानि शिवसूत्राणि इत्थं न भवति शिवेन उक्तमेव शिवसूत्रम् अन्यैः उक्तं किरणेन उक्तं किरणसूत्रम् अक्षयेन उक्तं अक्षयसूत्रं प्रकाशेन उक्तं अंधारसूत्रं प्रकाशसूत्रं बापूना उक्तं बापुसूत्रं
प्रसादेन उक्तम महाप्रसाद सूत्रम तथा शिवेन उक्तम शिवसूत्रम तत्सूत्रम एकमस्ति किल न चतुर्दश सन्ति अतः बहुवचनं जातं शिवसूत्राणि शिवसूत्राणि यानि सन्ति शिवसूत्राणि अपि किं वक्तव्यम् उपदेशः एव अन उपदेशे अन्त्यम् उपरि आगच्छतु ग्रन्थे शिवसूत्राणि उपदेशाः सन्ति उपदेशे अन्त्यम् इत्युक्ते लास्ट शेवटी उपदेशे ऐ उन् इत्यत्र अन्त्यं कः नकारः ऐ उन् रुर् लुक् इत्यत्र अन्त्यः कः वदेयुः अहं किं पृष्टवान् अहं किं पृष्टवान् वद वद अहं किम् उक्तवान् किं पृष्टवान् न भवन्तः मराठ्यां वदेयुः भवन्तः मराठ्यां वदेयुः अहं किं पृष्टवान् रे प्रसाद रुलुक् इत्यत्र अन्त्यः कः इति अहं पृच्छन् अस्मि भवन्तः वदति लकार रुलुक् इत्यत्र लकार वर्तते किल लकाराः तु दशलकाराणि एव दशलकाराः एव सन्ति लट् लकार लोट् लकार लङ् लकार रुलुर्लुक् इत्यत्र लकारः कुतः आयाति भवति भवतः भवन्ति लट् लकारः भवतु भवतां भवन्तु लोट् लकारः अभवतः भवतां भवन् लङ् लकारः भवेत् भवतां भवेयुः विधिलिङ् लकारः भूयात् भूयात् एव न भूयात् भूयास्तां भूयासु इति आशीर्लिङ् लकारः भविता भवितारो भवितारो इति लुङ् लकारः भविष्यति भविष्यतः भविष्यन्ति इति लुट् लकारः बभूव बभूवतु बभूव इति लिट् लकारः अभूत् अभूताम् अभूवन् इति लुङ् लकारः इति सर्वेषां लकाराणां परिचयनं तु जातं नु तर्हि रुर्लुक् इत्यत्र लकारः क इति अहम् इति पृष्टवान् इति वदति भवन्तः रुर्लुक् इत्यत्र अन्त्यः कः वर्णः अस्तु ककारः इति वक्तव्यं समीचीनं उक्तवान् ककारः वर्णात् कारः इति वार्तिकः अस्ति न ह्यः उक्तवान् नु अहं वर्णात् कारः क इति वर्णः वर्तते तर्हि वार्तिककारः वदन्ति वर्णात् कारः इति योजनीयम् अतः क इति न वक्तव्यं केवलं किं वक्तव्यं तर्हि ककारः तस्य अर्थः क एव भवति अतः रुर्लुक् इत्यत्र अन्त्यः कः क उपदेशे अन्त्यं रुर्लुक् ऐऊन् एतानि सूत्राणि उपदेशाः सन्ति यतोहि उपदेशानां यत् संग्रहणं वर्तते तस्मिन् वाक्येषु संग्रहेषु शिवसूत्राणाम् उल्लेखः दृश्यते उपदेशाः नु यावन्त्यः सर्वे उपदेशाः सन्ति एतेषु सर्वेषु शिवसूत्राणामपि उल्लेखः अस्ति अतः शिवसूत्राणि अपि के सन्ति उपदेशाः अथ अयूणोपि उपदेशः रुर्लुक् अपि उपदेशः उपदेशे अन्त्यं रुर्लुक् इत्यत्र अन्त्यं कः वर्तते यः ककारः अस्ति स उपदेशे अस्ति न वा ऋषि उपदेशे अस्ति न वा कस्मात् अस्ति मराठ्यां वद अस्तु तदेव शिवसूत्रमस्ति तावता एव तस्य उपदेशत्वं सिद्धम् अन्यैः कैश्चित् मार्गैः पथिभिः वा तस्य उपदेशत्वं साधनं न कर्तव्यं तत् शिवसूत्रमस्ति शिवसूत्राणाम् उल्लेखः उपदेशे सन्ति अतः तत् अभूत् ऐउन् उपदेशमस्ति रुल्लुक् अपि उपदेशः वर्तते हयवरड् अपि उपदेशः अस्ति एव उपदेशः अस्ति उपदेशे अन्त्यम् ऐउन् इत्यत्र ऐउन् उपदेशः अस्ति तत्र अन्त्यः कः वर्तते ऐउन् इत्यत्र नकारः उपदेशे अन्त्यं हल् तद् हल् अस्ति न वा हल् तत् शिवसूत्राणि निष्कासयतु हल् इत्युक्ते कः हकारात् आरभ्य लकारपर्यन्तं हयवरल यमङ्गरन झपगडद जवगडद खपचडद चडत कप शशसः
यावत्पर्यंतं सर्वे वर्णाः हलि आयाति, हलि आयाति, सर्वे वर्णाः कस्मिन् आयाति, हलि आयाति, हकारात् आरभ्य लकारपर्यन्तं हयवरल यमंगनन जबगर्द जबगर्द खपजडद जडद कप शेषस ह यावत्पर्यंत हलि आयाति, आयाति न वा, आयाति। तरी हल उपदेश अंत्यम हल यह ऐ उण् इत्यत्र यह नकारः वर्तते, स हलि आयाति न वा। हयवरल यमंगनन जबगर्द जबगर्द खपचटत चटत कप शशस हयवरल यमंगन न हलि आयाति। अरे तो न ह मध्ये येतो का, हल मध्ये येतो का नाही। ऐउण उपदेश अंत्यम हल, उपदेश अंत्यम हल अपेक्षितम, ऐउण इत्यत्र अंत्यम नकारः वर्तते, स हलि आयाति न वा। अतः यह नकारः वर्तते, स उपदेश अस्ति। ऐउण इत्यत्र वर्तते अतः उपदेश अस्ति। अत्र अपेक्षितम उपदेश अंत्यम अपेक्षितम, तत् अंत्यम अस्ति, अस्ति अंत्यमपि अस्ति, उपदेश अंत्यम। तद् हल अपेक्षितम न तु अच अपेक्षितम। अच यदि स्यात् चेत् तस्य गणना स्वरे भवति। अकारात् आरभ्य चकारपर्यन्तं यावन्त्यः वर्णाः सन्ति ते सर्वे के सन्ति, स्वराः सन्ति। अतः तान् सर्वान् वर्णान् अच् वदति। ऐ उरुर्लु ए ओ ऐ औ नव वर्णाः स्वराः सन्ति। ऐ उरुर्लु ए ओ ऐ औ एते नववर्णाः सन्ति। अ इ उ रुर्लु ए ओ ऐ औ बभूव अभूत्। हाँ, तर्हि कति नववर्णाः, ते नववर्णाः के सन्ति, स्वराः सन्ति। अत्र स्वरा अच् अच् उक्तवन्तः किल वृत्तौ, न हल उक्तवन्तः इति वरदराजाचार्याः। उपदेशे अंत्यम अपेक्षितम, उपदेश अपेक्षितम, ऐवन् उपदेश अस्ति। अंत्य अपेक्षितम, नकारः अन्ते अपि अस्ति। पुनश्च तत्र हल अपेक्षितम, हल अपि अस्ति। उपदेश अंत्यम हल यदि स्यात् चेत् इत् स्यात्, इत् स्यात्। इत् का वर्तते, इत् संज्ञा अस्ति। इत् का वर्तते, अत्र प्रथमं पत्रं निष्कासयतु। एतत् अत्र किं लिखितम्, अथ संज्ञा प्रकरणं दृश्यते, सर्वैः दृष्टं। किमस्ति तत्र, अथ संज्ञा। अतः एतस्मिन् प्रकरणे केवलं संज्ञा एव पाठयति, केवला संज्ञा एव पाठयति वा केवलाः संज्ञाः पाठयति, मालाः इव केवलाः संज्ञाः पाठयन्ति। अतः हलन्त्यम् अनेन सूत्रेण का संज्ञा कृता, इत् संज्ञा कृता। का संज्ञा कृता, इत् संज्ञा कस्य कृता, उपदेशे ये अन्त्याः सन्ति तेषां सर्वेषाम् इत् संज्ञा भवेत्। उदाहरणरूपेण अहम् अत्र शिवसूत्रं गृहीतवान्। भवन्तः प्रत्ययः अपि ग्रहीतुं शक्नोति, आदेशः अपि ग्रहीतुं शक्नोति, आगमः अपि ग्रहीतुं शक्नोति, धातुपाठः, गणपाठः, एते सर्वे उपदेशाः सन्ति। अनि एतेषु सर्वेषु यः अन्त्यः वर्तते स यदि हल स्यात् यदि चेत् तस्य का संज्ञा भविष्यति, इत् संज्ञा। उदाहरणरूपेण भवन्तः प्रत्ययः न पठितवन्तः, आदेशः न पठितवन्तः, आगमः न पठितवन्तः, धातुपाठः अपि न पठितवन्तः, गणपाठः अपि भवन्तः न पठितवन्तः। अतः भवन्तः सर्वे शिवसूत्राणि पठितानि। अतः अहम् उदाहरणं कस्य गृहीतवान्, शिवसूत्रस्य। ऐ उन् इति उपदेशः वर्तते, तस्य अन्ते नकारः अस्ति, स नकारः हलि आयाति। अतः उपदेशे स्यात्, अन्त्य स्यात्, स यदि हल स्यात् चेत् तस्य इत् संज्ञा भवति। अतः भवद्भिर्किं पठितम् इदानीं, चतुर्दशानाम् इत् संज्ञा जाता। ऐ उण् इत्यत्र नकारः, तस्य इत् संज्ञा। रुर्लुक् इत्यत्र ककारः, तस्य इत् संज्ञा। ए ओङ् इत्यत्र ङकारः, तस्य इत् संज्ञा। ऐ औच् इत्यत्र चकारः, तस्य इत् संज्ञा। हयवरट् इत्यत्र टकारः वर्तते, तस्य टकारस्य अपि इत् संज्ञा। लन् इत्यत्र नकारः, नकारः न तु नकारः, नकारः, तस्य अपि इत् संज्ञा। यमङ्गणनम् इत्यत्र मकारः, तस्य अपि इत् संज्ञा। इति कति वर्णाः सन्ति ते,
चतुर्दश। अतः सर्वेषां हलन्त्यम इति अनेन सूत्रेण का संज्ञा जाता? इत संज्ञा। उपदेशे अन्त्यम हल इत स्यात्। उपदेश नाम किम? आद्योच्चारणम। केषाम आद्योच्चारणम? पाणिनेः आद्योच्चारणम। केषाम आद्योच्चारणम? कात्यायनस्य आद्योच्चारणम। केषाम आद्योच्चारणम? पतंजलि महोदयस्य आद्योच्चारणम। उपदेश आद्योच्चारणम। तद आद्योच्चारणम तस्य संग्रहणम अहम कृतवान्। प्रत्ययः अपि आद्योच्चारणम, शिवसूत्राणि अपि आद्योच्चारणम, उपदेश आदेशः अपि आद्योच्चारणम। एकः द्वे त्रयः चतुर्थः पञ्चमः षष्ठः सप्त आद्योच्चारणानि सन्ति। एतद् उच्चारणं केन कृतं? न तु केवलं पाणिनिना कात्यायनेन, न तु पतंजलि महोदयेन। तत्र शिवसूत्रमस्ति, अतः महेश्वरस्य अपि तत्र ग्रहणं भवेत्। एते माहेश्वराणि सन्ति, अतः महेश्वरात् ते प्राप्तानि, तानि सूत्राणि महेश्वरात् प्राप्तानि। अतः तस्य चतुर्थः वक्ता कः वर्तते? महेश्वरः। वक्ता इत्युक्ते तत्तु मुखेन न उक्तवन्तः ते तु ढक्कां न नादनु, ततः एतानि सूत्राणि आगतानि। अतः वक्ता न एतस्य सूत्रस्य यथा मन्यताम् अहम् उक्तवान् राम, एतस्य वक्ता कः अस्मि? अहमस्मि। भवन्तः उक्तवन्तः मन्यताम् घुबड इति उक्तवन्तः, तर्हि तस्य वक्ता को अस्ति? अहं, त्वमसि। तथैव शिवसूत्राणि के उक्तवन्तः? न केपि उक्तवन्तः, वादितवन्तः। अतः एतानि यानि सूत्राणि सन्ति, एतेषां सर्वेषां सूत्राणां वक्ता महेश्वरः न, एतेषां सूत्राणां वादकः महेश्वरः। वादकः वादनेन आगतवन्तः। किं वक्तव्यं? नपुंसकलिंगी भवेत् नो। हे सूत्र त्यांच्या वाजवण्यातून आले। एतस्य कृते शत्रुप्रत्यय तस्य प्रयोगः करणीयः। न निष्ठा प्रत्यय आगत नपुंसकलिंगी कथं भवति तत्? पठितवान् पुल्लिंगी, पठितवान् पठितवन्तौ। स्त्रीलिंगी पठितवती पठितवत्यो पठितवत्यः। नपुंसकलिंगी कथं भवति? जगत्वत्। जगत् जगति जगन्ति, पठितवान् पठितवन् पठितवन्ति कथं भवति? अहं तु न जाने। अस्तु। एतस्य वादकः महेश्वरः वर्तते। अस्तु। उपदेश आद्योच्चारणम्। उपदेश इत्युक्ते किम्? आद्योच्चारणं। तर्हि आद्योच्चारणं किं? तर्हि तस्य आद्योच्चारणस्य अहं संग्रहणम् उक्तवान् एतस्मिन् श्लोके। यद् मया उक्तमत्र श्लोकः भवन्तः एतस्मात् ग्रन्थदपि ज्ञातुं शक्नोति। धातु सूत्रगणोनादि वाच्यलिङ्गानुशासनम् आगमा प्रत्ययादेशा उपदेशा प्रकीर्तिताः। एतस्मिन्नपि श्लोके आद्योच्चारणम् इत्युक्ते उपदेशम् एव कथितम्। अस्तु। सूत्रेषु अदृष्टं पदं सूत्रान्तरात् अनुवर्तनीयम्। सूत्रेषु अदृष्टं पदं, सूत्रे आदौ एतत् चिन्तनीयं, सूत्रे कानि पदानि दृश्यन्ते? हलन्त्यमित्यत्र हल एकं पदम्, अन्त्यम् इति द्वितीयं पदम्। अनुवृत्तौ कति पदानि दृश्यन्ते? पञ्चपदानि। उपदेशे अन्त्यं हल इत स्यात्। कति पदानि दृश्यन्ते? वृत्तौ कति पदानि दृश्यन्ते? पञ्चपदानि। उपदेशे अन्त्यं हल इत स्यात्। सूत्रे कति पदानि दृश्यन्ते? हल अन्त्यम्। अथ पञ्च ये पदानि सन्ति, ततः द्वयोः पदयोः व्यवकलनं करोतु। कति पदानि तत्र अवशिष्यन्ते? पदत्रयम् अवशिष्यते। कः? उपदेशे इत स्यात्। उपदेशे इत स्यात्। तानि पदानि सूत्रे दृष्टम अदृष्टम वा? सूत्रात ते पद दिसतात की दिसत नाही?
अदृष्टमस्ति सूत्रेषु अदृष्टं पदम् उपदेशे इत स्यात् उपदेशे इत स्यात् इति त्रयपदानि त्रिपदानि सूत्रे तानि पदानि दृश्यन्ते न वा न दृश्यन्ते अतः सूत्रेषु तानि पदानि दृष्टम अदृष्टम वा सूत्रेषु अदृष्टम पदम कानि तानि पदानि उपदेशे इत स्यात् सूत्रेषु अदृष्टम पदम सूत्रांतरात अनुवर्तनीय दुसऱ्या सूत्रातून घ्यावीत सर्वत्र असं सगळीकडे या सूत्रात दिसून राहिले का ते नाही मग ते दुसऱ्या सूत्रातून घ्यावीत अनुवर्तनीय तमेव अनुवर्तनम इति वदति सूत्रेषु अदृष्टं पदम सूत्रांतरात अनुवर्तनीयम अनुवर्तनीयम इत्युक्ते अत्र मन्यताम इदानीं पर्यन्तम तेषाम् आनयनं करणीयम् एतस्मिन् सूत्रे हलन्त्यम् एतस्मिन् सूत्रे उपदेशे इच्छात् एतानि पदानि न दृश्यन्ते अदृष्टा तानि पदानि अदृष्टानि सन्ति तान् सर्वान् अन्यस्मात् आनयतु जय श्रीराम शिकतं का सोमच्या शाळेत असते असते असं राहते हा हा अस्तु तर्हि सूत्रेषु अदृष्टं पदम जय श्री जय श्री जय श्री हाँ हलन्त्यमित्यस्य अर्थः जातः किल तर्हि उपदेशे अन्त्यं हल ईत् स्यात् उपदेशाः बहवः सन्ति इदानीन्तनं भवन्तः यः उपदेशः पठितवन्तः स शिवसूत्रमस्ति नाम शिवसूत्राणि सन्ति अतः उदाहरणरूपेण अहम् उक्तवान् चतुर्दशानाम् इत् संज्ञा जाता न क ट इति एतेषाम् इत् संज्ञा जाता कस्मात् जाता तानि सर्वाणि ते सर्वे वर्णाः उपदेशे स्यात् अन्त्यः अपि स्यात् ते सर्वे हल अपि स्यात् हल अपि स्युः ते सर्वे अतः तेषां सर्वेषाम् इत् संज्ञा जाता केन सूत्रेण कृता सा इत् संज्ञा हलन्त्यं सूत्रेण पुनश्च प्रत्ययाः ये सन्ति तत्रापि केषाञ्चित् इत् संज्ञा भविष्यति तत् यदा आगमिष्यन्ति प्रत्ययाः तदा हलन्त्यम एतस्य एव प्रयोगः तत्र भविष्यति एतेन सूत्रेण तेषां सर्वेषाम् इत् संज्ञा भविष्यति प्रत्ययाः ये सन्ति तेषां सर्वेषां प्रत्ययानाम् अन्ते यः हल् स्यात् तस्य इत् संज्ञा आदेशाः सन्ति आदेशानाम् अन्त्यः यः हल् स्यात् सोऽपि उपदेशे आयाति अतः तस्यपि इत् संज्ञा भविष्यति यदा आदेशस्य उदाहरणम् आयास्यति तदा तस्य इत् संज्ञा कर्तव्या पुनश्च तस्य इत् संज्ञा केन भविष्यति हलन्त्यम् इति सूत्रेण भविष्यति अस्तु तर्हि अयुण् इत्यत्र नकारस्य का संज्ञा जाता अन्त्यसंज्ञा जाता हलन्त्यम् अनेन सूत्रेण अयुण् इत्यत्र नकारस्य का संज्ञा जाता का संज्ञा जाता तो आया तुटीने दृश्य सांगेल मग असं चालू असते त्याला यावत्पर्यन्तम् अहं यद् यद् उक्तवान् नु तस्य मराठ्यं यदि एकस्मिन् एव वाक्ये
तस्य अनुवादः यदि कर्तव्ये सति चेत् कथं करणीयम्? आंधळ दळतय कुत्रपीठ खातय. आंधळ दळतय कुत्रपीठ खातय इत्थमेव तस्य अनुवादः भवेत्. तर्हि कुत्रः के सर्वे क्ष्वाणाः एव सन्ति. अंधः कः? अहम् अंधः. मी आंधळा आणि तुम्ही पीठ खाणारे कुत्रे सगळे. एक बाई होत्या, म्हणजे मी जिथं राहायचो आळंदीला, त्या रामसुखदासजींच्या प्रत्यक्ष शिष्य होत्या. तर त्या ऋषिकेशला जेव्हा राहायच्या, मग तिथं एक असा श्रोता होता, तो म्हणजे त्या आश्रमाचा तो भूषणच होता. म्हणजे जणू काही त्या आश्रमाचा तो काय होता, म्हणजे वैभवच होता, भूषणच होता. कळवळ काही नाही. कोणी उलसा घासला की हा जोऱ्यानं हाशे. कोणी उलसा घासला की हा जोऱ्यानं हाशे. मग त्याला काहीच कळत नाही ते विषय काय चालू आहे. पण मग हसला माणूस बोलला आहे की मग तो प्रदर्शनात येते बा, मग म्हणून मग तो जोरानं हसायचा. मग आता एका जणाचं काय, स्वामीजी बोलले आणि मग त्यानं एक श्रोता ध्यानात ठेवला किंवा समजा कोण ऐकते बा मन लावून, अक्षय ऐकते, मग अक्षयकडे पाहायचं. मग अक्षयनं असं केलं, ही तो करे ही, म्हणजे अक्षयनं फक्त असं करावं ही की हो, मग ही करणार, याचा असा कार्यक्रम असायचा. आणि नेमकं सिरियस विषय सुरू. मग त्या अक्षयचं काही लक्ष नाही. इकडून एका माणसानं काहीतरी जोक केला, काहीतरी हालचाल केली. मग इकडलं याले थोडी दिसणार आहे, याले फक्त कोण दिसे, अक्षय. आणि हा अक्षय त्याला कोण हसला यानं असं, हा जोर हसायला लागला पुढे बसून. मग याले म्हणायचं स्वामीजी आंधळे आणि ते कुत्र खाऊन राहिले पीठ. काहीच मिळलं नाही. कशासाठी दळणं चालू आहे आणि खाऊन कोण राहिलं. अयून इत्यत्र नकारस्य का संज्ञा जाता, ते येते महोदया उक्तवंत अंत्य संज्ञा जाता. इथे का संज्ञा जाता ऋषी अस्तु तरी अस्तु हलंत्यम इत संज्ञा जाता. तरी तत् सा या इत संज्ञा वर्तते, तस्या इत संज्ञायाः किं करणीयं. तर्हि वर्तते वदन्ति लोपः करणीयः. कस्य लोपः करणीयः? इतः जगतः षष्ठी विभक्त्याः एकवचनम्. इतः जगतः भगवतः इतः लोपः करणीयः. इतः इत्युक्ते यः इत् संज्ञकः वर्तते, इत् संज्ञाः कुत्र लोप भवति, किरण तव संज्ञा वर्तते, तस्य लोप भवति किल. यदि लोपः करणीयः स्यात् चेत् संज्ञीय वर्तते तस्य लोपः भवेत्. जय श्रीराम. बोल. एक मिनिट. अरे एवढ्यात आला काय? हा हा, म्हणजे कधी तो 1 वाजता आलेला आहे. हा 150 रुपये कटले म्हणून आपले, असं आहे ना. पाहिजे बरोबर, मग भरून टाकतो आता समजा. हां बरोबर. हां हां बरोबर. बरोबर. हो हो, पण आपल्या पोरांनी दिलेले आहेत ना वाटते. हो ना, पण पोरांनी दिलेले आहेत ना वाटते पैसे रे. बरोबर बरोबर बरोबर. हां ठीक आहे ठीक आहे ठीक आहे. मग मला सांग, तू तसं सांग, तसं त्या क्रमानं करू. हा आपण चालतो. जय श्रीराम. हाणून राहिला तो तेवढं त्याच्या जीवाला राहू दे बिचारायला काय. अस्तु. तर्हि तस्य इतः किं करणीयम्. इतः इत्युक्ते इत संज्ञकस्य, इत संज्ञाः किं करणीयम्. इत संज्ञा तु संज्ञा वर्तते, तस्य किं लोपः भवति किल. तस्य इतः किं करणीयम्. इतः इत्युक्ते
इत् संज्ञकस्य इत् संज्ञकाः के सन्ति भवन्तः यावन्त्यः पठितवन्तः ते इत् संज्ञकाः के न क ट न एते सर्वे ते इत् संज्ञकाः सन्ति यतोहि ते शिवसूत्रेषु इत्युक्ते उपदेशेषु उपदेशे अपि अन्ते स्यात् तथैव अन्ते स्यात् पुनः हल् अपि ते स्युः अतः तेषां सर्वेषाम् इत् संज्ञा भवति पुनः इत् संज्ञकानां किं करणीयं तर्हि अदर्शनं लोपतस्य लोपः तस्य लोपः इति तृतीयः सूत्रः वर्तते तस्य लोपः दृश्यते तस्य लोपः तस्येतो लोपः तस्य एकषष्टिः लोपः एकादश तस्य इतः एकषष्टिः तस्य इतः लोपः स्यात् लोपः एकादश स्यात् एकादश तस्य इतः लोपः स्यात् तस्य इतः किं स्यात् लोपः स्यात् अहं हलन्त्यं सूत्रमहं पाठितवान् पुनश्च तदनन्तरं तस्य लोपः एव पाठयन् अस्मि अदर्शनं लोपः तत् पुनश्च पाठयामि तस्य इतः लोपः स्यात् तस्य इतः लोपः स्यात् तस्य इतः लोपः स्यात् तस्य किम् अर्थः भवेत् इतः लोपः स्यात् इतः लोपः स्यात् ये इतः सन्ति तेषां सर्वेषां किं भवेत् लोपः भवेत् लोपः स्यात् नादयः अण् आद्यर्थाः ननु यदि ऐ उन् षड् लिखितं नु नादयो इत्यस्य उपरि अधः टिप्पण्यां पश्यतु बुडी तुला भेटायला आलती काय आता काय गेली दुसरी कोण आलती की तुझ्या आलती फक्त असं ननु यदि ऐउन इत्यादिषु सूत्रेषु नकारादीनां इत् संज्ञा लोपौ क्रियेते तर्हि तद उच्चारणमेव न कार्यम् इति अतः आह नादयः इति नकारादयः लकारपर्यन्ताः ऐ उन् इत्यत्र नकारः ततः आरभ्य हल् अन्तिमं सूत्रं किं वर्तते हल् तत्र लकारपर्यन्तं सर्वे सूत्रान्त्यवर्णाः सन्ति नु ते वर्णाः सर्वे के सन्ति सूत्रान्त्यवर्णाः सर्वेषु सूत्रेषु अन्त्यवर्णाः ते 14 वर्णाः सन्ति सूत्रान्त्यवर्णाः अनादि प्रत्याहारार्थाः ते कस्य कृते ते इत् संज्ञा भवति इतः किं करणीयम् अदर्शनं लोपः तेषां सर्वेषां लोपः करणीयं तर्हि यदि लोपः एव क्रियते चेत् उच्चारः वा दर्शनमपि कस्य कृते चेत् वदति अनाद्यर्थः मूलग्रन्थे अनाद्यर्थः नादयः इत् संज्ञकाः नादयः किं सन्ति तर्हि इत् संज्ञा इत्युक्ते तस्य किं करणीयम् इत् संज्ञायाः तर्हि अण् आद्यर्थः अन् इत्यस्य निर्मापनं करणीयं नु अण् भवति अक् भवति अच् भवति हल भवति अनाद्यर्थाः ते इत् संज्ञकाः कस्य कृते तेषां सर्वेषाम् इत् संज्ञकानां प्रयोजनं किम् अनाद्यर्थः इत्युक्ते 43 सूत्राणि एव तस्य इतः प्रयोजनम त्या सर्व इतांचं हे फळ आहे की 43 सूत्र बनतात कारण इत करून अदर्शन करणारच आहात तर मग काऊन आणले बुवा ते तर ते अनित्याधिक संज्ञा बनवण्यासाठी आणले जर हे 14 नसते तर ते 43 सूत्र बनले असते का असतो तरी हे नसते तर ते नसते हेतु हेतुमद्भाव इति वक्तव्यम इति 14 सूत्राणि ना भविष्येत चेत अनादि इति 43 सूत्राणि कथम अभविष्यत ज्ञातम नु हे नसते तर ते नसते इति हेतु हेतुमद्भाव तस्य कृते एव तस्य लकार क लकार अभविष्यत भविष्यतम भविष्यन्
अभविष्य भविष्यतम भविष्यत भविष्यम भविष्य भविष्याम हां रुलुंग लकार रुलुंग लकार तर रुलुंग लकारस्य प्रयोग इत्थम भवेत. हे जर झाले नसते तर ते झाले नसते, हे असते तर ते असते, तस्य कृते रुलुंग लकारस्य प्रयोग भवति. जर हे 14 इत संज्ञक नसते तर अन इत्यादी 43 सूत्र बनले नसते. यदि नकारादयाः 14 इत संज्ञकाः यदि न अभविष्यत चेत त्रयचत्वारिंशत्तमानि सूत्राणि न अभविष्यत, हे नसते तर ते 43 सूत्र बनले नसते. तरी नादयः अनाद्यर्थ नादयानाम इत संज्ञा जातानु हलन्त्यमिति अनेन सूत्रेण यदि इत संज्ञा एव कुर्वन्ति भवन्तः चेत् तस्य प्रयोजनं किम्? अनाद्यर्थाः अनित्यादयः ये प्रत्याहाराणि सूत्राणि तेषां निर्मितिकरणाय वा तेषां कृते एतेषां 14 प्रयोजनं वर्तते. अस्तु. तस्य लोपः. तस्य लोपः इत्युक्ते कस्य लोपः? इतः इत्युक्ते इत संज्ञकस्य लोपः. तर्हि लोपः इत्युक्ते किम्? उपरि तनं सूत्रम् अदर्शनं लोपः. लोपः इत्युक्ते किं मावली? अदर्शनं लोपः. अदर्शनं लोपः. प्रसक्तस्य अदर्शनं लोपसंज्ञं स्यात्. प्रसक्त विद्यमानस्य प्रसक्तस्य इत्युक्ते विद्यमानस्य यः विद्यमान वर्तते. पश्यतु अत्र अत्र नकारः विद्यमान अस्ति न वा? विद्यमान म्हणजे हयात असणं अस्ति न वा? अत्र नकारः विद्यमान अस्ति अस्ति. प्रसक्तस्य इत्युक्ते विद्यमानस्य अदर्शनम्. अदर्शनं दृश्यते किल इदानीं? न दृश्यते. यद् न दृश्यते नु तदेव तस्य लोपः. अदर्शनं व्याकरणं तु शब्दस्य अत्र रूपमस्ति. अतः अदर्शनम् इत्युक्ते अत्र अश्रवणमिति वदति. अदर्शनम् इति वदति चेत् कस्य विषयः प्रतीयते? नेत्रस्य विषयः प्रतीयते नु, न तु श्रोत्रस्य विषयमस्ति इति प्रतीयते. यदि अश्रवणं यदि ते अवक्षत् चेत् किं? श्रवणस्य इत्युक्ते श्रवणस्य विषयमस्ति इति प्रतीयते. अदर्शनम् इति वदति इत्युक्ते नेत्रस्य विषयता तत्र वर्तते नु. अदर्शनं यद्यपि अदर्शनं तत्र पदमस्ति तर्हि तस्य अर्थः तु अश्रवणं कुर्यात्. अग्रे आयास्यति. यदि व्याकरणस्य वार्ता वर्तते अत्र दर्शनस्य का स्थितिः? तत्र श्रवणस्य एव स्थितिः. अतः अदर्शनम् इत्युक्ते तस्य अश्रवणम्. ऐ उण् इत्यत्र नकारः वर्तते. तस्य अश्रवणम् एव अदर्शनम्. अदर्शनम् एव लोपः. अदर्शनं लोपः. यदर्शनम् 11 लोपः 11. प्रसक्तस्य 61 अदर्शनम् 11 लोपसंज्ञं 21. हाँ लोपसंज्ञं किम्? 21 स्यात् 11. लिखितम्? प्रसक्तस्य अदर्शनं लोपसंज्ञं स्यात्. अस्तु. एतद् अहं यद् श्लोकः उक्तवान् लिखितवान् वा तस्य पाठः भवेत् श्वः. अस्तु. पुंडलीकवरदा हरिविठ्ठल श्री ज्ञानदेव. कति कला जाता रे? और